अस्य श्रीरामरक्षास्तोत्रस्य भुजकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद्हनुमानकीलका श्रीसीतारामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रपाठे विनियोगः लोचनां निरदाभा नानालङ्कारदीप्ता दधतमरुजटा मण्डलां रामचन्द्र चरितं रघुनाथस्य शतकोटि प्रविस्तरा एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वानीलोत्पलश्याम रामं राजीवलोचनं जानके लक्ष्मणोपेता जटामकुटमण्डिता काशितूणधनुर्बाणं पाणिर्नक्तं चरान्तकम् स्वलीलया जगद्रातो माविरभूतमजं विभो रामरक्षां पठे प्राज्ञः पापग्निं सर्वकामदा शिरो मे राघवः पातो बालं दशरथात्मजः कौसल्येयो दृशो पातो विश्वामित्रप्रियश्रुते प्राणं पातो घद्रातः मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधे पातो कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातो भुजो भग्नेशकार्मुकः करौ सीतापतेः पातो हृदयं यामदग्नजे मध्यं पातु करध्वंसे नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटे पातो शक्तिने हनुमन्प्रभुः ऊरुरघुत्तमः पातो रक्षः कुलविनाशकृत् जानुनिशेतुकृत् पातो जङ्गे दशमुखान्तकः पादौ विभीषणाश्रितः पातु रामोऽखिलं वपुः एतां रामबलोपेता रक्षां यः सुकृति पठेत् स चिरायो सुखे पत्रे विजये विनये भवेत् पातालभूतलं व्योम चारिणः छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भक्तिं मुक्तिं च विन्दते जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितां यः कण्ठे धारये तस्य करस्थः सर्वसिद्धयः वज्रपञ्जरनामेदां यो रामः कवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामः श्रीलोकानां रामः श्रीमान् सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ
पुण्डरीकविशालाक्षौ चिरकृष्णाजिनम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथश्वेतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुस्मताम् रक्षः कुलनिहन्तारौ त्रायेतां नो रघोत्तमौ आत्मसज्जतनुषा विशुश्रिषा वक्षया सुकनिसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणः वक्रतः प्रतिशदैव गच्छताम् सन्नद्धः कवचे खड्गे चापबाणधरो युवा गच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथे शोरो लक्ष्मणानुचरो बले काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणः पुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपे नित्यां मदभक्तः श्रद्धयान्वितः अश्वमेधायुगं पुण्यां सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससां स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरां सीतापतिं सुन्दरां काकोत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियां धार्मिकां राजेन्द्रं सत्यसन्धं दशरथतनयां श्यामलां शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकां राघवां रावणाय रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकार्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृह्णामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालो नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनः लोकामि रामं रणरङ्गधीरा राजे वनेत्रा रघुवंशनादं कारुण्यरूपं करुणाकरं श्रीरामचन्द्र शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां
Gojyantam Rama Ramete Maduram Madurakshaam Aruhya Kavita Sakam Vande Valmiki Kokilam Apadam Apahartaram Dataram Sarvasampadam Lokabhiramam Sri Ramam Bhoyo Bhoyo Namamyaham Bharjanam Bhavabhijanam Marjanam Sukasampadam Tarjanam Yamajotanam Rama Rameti Garjanam Ramo Rajamani Sada Vijayate Shri Padukoshika Virichitam Rama Lakshastotram Tattvatri